स्त्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम्। कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। शुक्तिपाशामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियम्। मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्म श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह। आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम्। यः शुचि प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह। ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषताम्। कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियम्। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः। उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे। शुक्तिपाशामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियम्। मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि
श्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचे प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियं मनसः कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचे प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देव
पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्म श्रियं वासै मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासै मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्म श्रियं वासै मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासै मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम्
यः शुचि प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मेर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव कृतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाश्ययाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियं मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्म श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मेर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव कृतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाश्ययाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात्
गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम् मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सुक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव कृतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तराय च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम् मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सुक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये
शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियं मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रिये श्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे विचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिरमा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मिर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव ऋतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियं मनस कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रिये श्रेतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे विचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह
आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचे प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्यमयी लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वारतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये शिर्मा देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारा माद्रां ज्वलन्तीं तृप्ता तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामीहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमि शरणमहं प्रपद्ये लक्ष्मीर्मेर्मे नश्चितां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तव कृतोत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्य अलक्ष्मीः उपैतु मा देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृन्दिं ददातु मे शुक्तिपासामलां ज्येष्ठाम् अलक्ष्मी नाशयाम्यहम् अभूतिं समृद्धिश्च सर्वां निर्नुद मे गृहात् गन्धद्वारां दुरादशां नित्यतुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामीहोपहवे श्रियं मनसः कामाकुतिं वाचः सत्यमशिमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कन्दर्मा श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु सिग्नानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासये मे कुले आद्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयी लक्ष्मी जातवेदो म आवह आद्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो म आवह ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचे प्रयतो भूत्वा जुह्याद्दाज्यमन्वहं सूक्तं पञ्चदश चर्चं श्रीकामः सततं जपेत्। फलश्रुति पद्मानने पद्म ऊरु पद्माक्षी पद्मासंभवे त्वं मा भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे पुत्रपौत्रं धनं धान्यं हस्त अश्वदिग्वे रथं प्रजानां भवसि माता आयुष्यमन्तं करोतु मां धनम् अग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनम् इन्द्रो बृहस्पति वरुणं धनं शृण्ते वैनतेय सोमं पिबतु वत्रः सोमं धनस्य सोमिनो मह्यं ददान्तु सोमिनः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत सदा सरसिजनिलये सरोजहसते धवलतरांशुक गन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतकरी प्रसीद मह्यम्यहम्
विष्णुपत्नीं क्षमां देवी माधवीं माधवप्रियायां विष्णो प्रियसखीं देवी नमाम्य अच्युतं वल्लभां महालक्ष्मीच विद्महे विष्णुपत्नीच धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वम् आयुष्यम् आरोग्यं विधात पवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ॐ शान्ति शान्ति शान्तिः।